ஸ்ரீ குருபியோ நமஹ. அனைவருக்கும் நமஸ்காரம். தேவி என்றால் சக்தி வடிவான தெய்வீக அன்னை. கட்கம் என்றால் பாதுகாப்பு தரும் ஆயுதம், வாள், கவச்சம் போன்றது. மாலா என்றால் மாலை, ஸ்தோத்திரம், கீர்த்தனை அல்லது ஸ்துதி பாட்டு என்று பொருள். எவர் இந்த ஸ்துதியை துதிக்கிறார்களோ அவர்களின் கழுத்தில் அணிந்த மாலை போன்று கவச்சமாக இருந்து அவர்களை அன்னை காப்பாள். மிகவும் சக்தி வாய்ந்த ஆற்றல் மிக்க மந்திர அதிர்வுகளை கொண்ட ஸ்துதி இது. ஸ்ரீ சக்கரத்தில் வாசம் செய்யும் தெய்வங்களின் பெயர்களை தன்னகத்தை கொண்டது. மத்தியத்தில் அமர்ந்த ஸ்ரீ லலிதை சுற்றி அமர்ந்துள்ள 98 யோகினிகளையே இதனில் நாம் வணங்குகிறோம். அவர்களுக்குரிய இடம் மற்றும் சக்திகளை அவர்களின் செயல்களை மனதால் நினைத்து பெயரை பூரண அன்போடு உச்சரிக்க நம்முள் மிகப்பெரிய மாற்றங்களை உருவாக்கும் அதிர்வுகளை தன்னகத்தை கொண்ட மந்திர ஆற்றல் மிக்க சொற்களால் ஆனது இந்த ஸ்துதி. இதை பாராயணம் செய்தாலே இயல்பான தியானம் நிகழ்கிறது. அம்பிக்கையை நோக்கி செல்லும் பாதையின் கணித அமைப்பு கொண்டது ஸ்ரீ சக்கரத்தின் அமைப்பு. சாதகன் இந்த பிரபஞ்சத்தை கடந்து நிற்கும் பேரறிவான ஆற்றலை எவ்வாறு அடைகிறான் என்பதே அடுத்தடுத்த யோகினிகளின் அமைப்பிடமும் அவர்களின் செயல்பாடுகளை உணர்த்துகிறது. இதை ஜபிக்க ஜபிக்க சாதகன் தன்னுள் மெல்ல மெல்ல தன்னகத்துள்ளே உணர்ந்து கொள்கிறான். அன்னையே, உன்னை நீயே உள்ளபடி காண்பித்து அருள்க என்று பிரார்த்தித்து தினம் இதை பாராயணம் செய்தல் மிக மிக நல்லது. ஸ்ரீ வித்யா உபாசகர்கள் நவாவர்ண பூஜையில் கிடைக்கும் பலனை இந்த ஸ்ரீ தேவி கட்கமாலா சொல்வதன் மூலம் கிடைக்கும் என்பதாக அதன் விரிவாக்கமே இது என்றும் சொல்லப்பட்டுள்ளது. நாம் செய்ய வேண்டியதெல்லாம் இதை தினம் பாராயணம் செய்தலே. பின்னர் அன்னையின் காட்சியும் குருவும் தாமே வந்து அடுத்த படிக்கு அழைத்து செல்வார்கள் என்பது நிச்சயம். இவ்வளவு மகிமை பொருந்திய இந்த தேவி கட்கமாலா ஸ்தோத்திரத்தை பாராயணம் செய்யும் இடத்தில் ஏழ்மை அகலும், துன்பம், நோய்கள், மனக்குழப்பங்கள், எல்லா விதமான துயரங்களும் அகன்றுவிடும். சகல தேவதைகளுடன் கூடி அன்னை லலிதாம்பிகை அங்கு நிரந்தர வாசம் செய்வாள். ஆனந்தம் பொங்கும் செயல்கள் நித்தியமாய் அங்கு நிகழும். சகல ஐஸ்வர்யங்களும் பெருகும், சகல சம்பத்துகளும் வந்து சேரும் என்பதாக பல ஸ்ருதி கொண்ட ஸ்துதி இது. நாம ஸ்தோத்திரத்தை பார்க்கலாம். ஸ்ரீ தேவி கட்கமாலா ஸ்தோத்திரம். ह्रीङ्काराननगर्भितानलशिखां सौः क्लीं क्लां बिभ्रतीं सौवर्णाम्बरधारिणीं वरसुधा दौतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां स्रग्भूषिताम् उज्ज्वलां त्वां गौरीं त्रिपुरां परात्परकलां श्रीचक्रसञ्चारिणीम्। अस्य श्रीशुद्धशक्तिमाला महामन्त्रस्य उपस्थेन्द्रिय अधिष्ठायी वरुणादित्य ऋषिः, देवी गायत्री छन्दः, सात्विक ककार भट्टारक पीठस्थित कामेश्वराङ्कनिलया महाकामेश्वरी श्री ललिता भट्टारिका देवता। ऐं बीजं क्लीं शक्तिः सौः कीलकं मम खड्गसिद्ध्यर्थे सर्वाभीष्टसिद्ध्यर्थे पारायणे विनियोगः। ध्यानं तादृशं खड्गमाप्नोति येन हस्तस्थितेन वै 18 महाद्वीप सम्राट् भोक्ता भविष्यति। आरक्ता भान्त्रिनेत्राम् अरुणिम वसनां रत्नताटङ्करम्यां हस्ताम्भोजैः सपाशाङ्कुशमदन धनुस्सायकैर्विस्फुरन्तीम् आपीनोत्तुङ्गवक्षोरुहकलशलुटत्तारहारोज्ज्वलाङ्गीं ध्यायेदम्बोरुहस्ताम् अरुणिम वसनाम् ईश्वरीमीश्वराणाम्। श्रीदेवी सम्बोधनम्। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः। ॐ नमस्त्रिपुरसुन्दरी। हृदयदेवी, शिरोदेवी, शिखादेवी, कवचदेवी, नेत्रदेवी, अस्त्रदेवी, कामेश्वरी, भगमालिनी, नित्यक्लिन्ने, बेरुण्डे, वन्निवासिनी, महावज्रेश्वरी, शिवदूती, त्वरिते, कुलसुन्दरी, नित्ये, नीलपताके, विजये, सर्वमङ्गले, ज्वालामालिनी, चित्रे, महानित्ये, परमेश्वर परमेश्वरी, मित्रेशमयी, षष्ठीशमयी, उड्डीशमयी, चर्यानाथमयी, लोपामुद्रामयी, अगस्त्यमयी, कालतापशमयी, धर्माचार्यमयी, मुक्तकेशीश्वरमयी, दीपकलानाथमयी, विष्णुदेवमयी, प्रभाकरदेवमयी, तेज तेजो देवमयी मनोज देवमयी कल्याण देवमयी रत्न देवमयी वासुदेवमयी श्रीरामानन्दमयी अणिमा सिद्धे लघिमा सिद्धे गरिमा सिद्धे महिमा सिद्धे ईशित्व सिद्धे वशित्व सिद्धे प्राकाम्य सिद्धे भुक्ति सिद्धे इच्छा सिद्धे प्राप्ति सिद्धे सर्वकाम सिद्धे ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराही माहेन्द्री चामुण्डे महालक्ष्मी सर्वसंक्षोभिनी सर्वविद्राविणी सर्वाकर्षिणी सर्ववशङ्करी सर्वोन्मादिनी सर्वमहाङ्कुशी सर्वकेचरी सर्वबीजे सर्वयोनि सर्वत्रिकण्डे त्रैलोक्यमोहनचक्रस्वामिनी प्रकटयोगिनी कामाकर्षिणी बुद्ध्याकर्षिणी अहङ्काराकर्षिणी शब्दाकर्षिणी स्पर्शाकर्षिणी रूपाकर्षिणी रसाकर्षिणी गन्धाकर्षिणी चित्ताकर्षिणी धैर्याकर्षिणी स्मृत्याकर्षिणी नामाकर्षिणी बीजाकर्षिणी आत्माकर्षिणी अमृताकर्षिणी शरीराकर्षिणी सर्वाशा परिपूरकचक्रस्वामिनी गुप्तयोगिनी अनङ्गकुसुमे अनङ्गमेखले अनङ्गमदने अनङ्गमदनातुरे अनङ्गरेखे अनङ्गवेगिनी अनङ्गाङ्कुशे अनङ्गमालिनी सर्वसंक्षोभणचक्रस्वामिनी गुप्ततरयोगिनी सर्वसंक्षोभिनी सर्वविद्राविणी सर्वाकर्षिणी सर्वह्लादिनी सर्वसम्मोहिनी सर्वस्तम्भिनी सर्वजृम्भिनी सर्ववशङ्करी सर्वरञ्जनी सर्वोन्मादिनी सर्वार्थसाधिके सर्वसम्पत्तिपूरिणी सर्वमन्त्रमयी सर्वद्वन्द्वक्षयङ्करी सर्वसौभाग्यदायकचक्रस्वामिनी सम्प्रदाययोगिनी सर्वसिद्धिप्रदे सर्वसम्पत्प्रदे सर्वप्रियङ्करी सर्वमङ्गलकारिणी सर्वकामप्रदे सर्वदुःखविमोचनी सर्वमृत्युप्रशमणी सर्वविघ्ननिवारिणी सर्वाङ्गसुन्दरी सर्वसौभाग्यदायिनी सर्वार्थसाधकचक्रस्वामिनी कुलोत्तीर्णयोगिनी सर्वज्ञी सर्वशक्ति सर्वैश्वर्यप्रदायिनी सर्वज्ञानमयी सर्वव्याधिविनाशिनी सर्वाधारस्वरूपी सर्वपापहरे सर्वानन्दमयी सर्वरक्षास्वरूपिणी सर्वेप्सितफलप्रदे सर्वरक्षाकरचक्रस्वामिनी निगर्भयोगिनी वशिनी कामेश्वरी मोदिनी विमले अरुणे जयिनी सर्वेश्वरी कौलिनी सर्वरोगहरचक्रस्वामिनी रहस्ययोगिनी वाणिनी चापिनी पाशिनी अंकुशिनी महाकामेश्वरी महावज्रेश्वरी महाभगमालिनी सर्वसिद्धिप्रदचक्रस्वामिनी अतिरहस्ययोगिनी श्रीमहाभट्टारिके सर्वानन्दमयचक्रस्वामिनी परापरातिरहस्ययोगिनी त्रिपुरे त्रिपुरेशी त्रिपुरसुन्दरी त्रिपुरवासिनी त्रिपुराश्रीः त्रिपुरमालिनी त्रिपुरासिद्धे त्रिपुराम्बा महात्रिपुरसुन्दरी महामहेश्वरी महामहाराज्ञी महामहाशक्ति महामहागुप्ते महामहाज्ञप्ते महामहानन्दे महामहास्कन्दे महामहाशये महामहाश्रीचक्रनगरसाम्राज्ञी नमस्ते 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 नमः। फलश्रुति एषा विद्या महासिद्धिदायिनी स्मृतिमात्रतः अग्निवातो महाक्षोभे राजा राष्ट्रस्य विप्लवे लुण्ठने तस्करभये सङ्ग्रामे सलिलप्लवे समुद्रयान विक्षोभे भूतप्रेतादिके भये अपस्मारज्वरव्याधिमृत्युक्षामादिजे भये। शाकिनी पूतना यक्ष रक्ष कूष्माण्डजे भये मित्रभेदे ग्रहभये व्यसनेष्वाभिचारिके अन्येष्वपि च दोषेषु माला मन्त्रं स्मरेन्नरः सर्वोपद्रव निर्मुक्तः साक्षात् शिवमयो भवेत्। आपत्काले नित्यपूजां विस्तारात् कर्तुमारभेत्। एकवारं जपध्यानं सर्वपूजाफलं लभेत्। नवावरणदेवीनां ललिताया महौजसः एकत्र गणनारूपो वेदवेदाङ्गगोचरः सर्वागमरहस्यार्थः स्मरणात् पापनाशिनी ललिताया महेशान्या माला विद्या महीयसी नरवश्यं नरेन्द्राणां वश्यं नारी वशङ्करम् अणिमादिगुणैश्वर्यं रञ्जनं पापभञ्जनं तत्तदावरणस्थायी देवतावृन्दमन्त्रकं माला मन्त्रं परं गुह्यां परं धाम प्रकीर्तितं तस्मात् गोप्यतरात् गोप्यं रहस्यं मुक्तिदम्। शक्तिमाला पञ्चदा स्यात् शिवमाला च तादृशी द्वन्मालाभितादृक् स्यात् देवं पञ्चदशक्रमात्। इति श्रीवामकेश्वरतन्त्रे उमामहेश्वरसंवादे श्रीदेवी खड्गमाला स्तोत्ररत्नं समाप्तम्। श्रीगुरुभ्यो नमः।